श्रीकमला कवचम्। ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। नार्चनं तस्य देवेशे मन्त्रमात्रं जपे नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः। विद्यार्थिना सदा सेव्या विशेष विष्णुवल्लभा अस्याश्चतुर चरे विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिः रमा कीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धये जपे विनियोगः। अथ कवचम् ऐङ्कारी मस्तके पातु वाग्भवी सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करी चिक्नाया मुखवृत्ते च कर्णयो गण्डयोर्नसी ओष्ठादरे दन्तपङ्कौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः सर्वाङ्गे पातु कामेशी महादेवी समुन्नतिः युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवी सर्वदा पातु मां हरिगेहिनी रमा पातु सदा देवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी विजया पातु भवने जया पातु सदा मम शिवदूती सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यमुग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रि सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पान्तु मुद्राः पान्तु सदा मम मातरः पान्तु देव्यश्च चक्रस्था योगिनी गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवीं च लक्ष्मी सर्वसमृद्धिदा इति ते कथितं दिव्यं कवचं सर्वसिद्धये यत्र तत्र न वक्तव्यं यदिच्छेदात्मनो हितं शटाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन न स्तवं दर्शये दिव्यं सन्दर्श्य शिवः भवेत् कुलीनाय महोच्चाय दुर्गा भक्तिपराय च वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं निजशिष्याय शान्ताय धरणे ज्ञाने तथा दद्यात् कवचं युक्तं सर्वतन्त्रसमन्वितं विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुकैः परशुक्रैश्च नानागन्धसमन्वितैः गोरोचना कुङ्कुमेन रक्तचन्दनकेन वा सुतीर्थौ शुभयोगे वा श्रवणायां रवे दिने अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मदासु च पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च कौलवे बालवे चैव वणिजे चैव सत्तमः शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजे देवीं सनातनीं मत्स्यमांसैः शाकसूपैः पूजयेत् परदेवता धृतादैः सोपकरणैः पूपसूर्पैर्विशेषतः ब्रह्मणोऽम्भोजायित्वादौ प्रीणयेत् परमेश्वरीं बहुना किमिहोक्तेन कृतेत्वेवं दिनत्रयं तदादरेन्महारक्षं शङ्करेणाभिभाषितं द्वेषणादीनि लभते नात्र संशयः स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हर साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेदस्तु तस्य सिद्धिदरदूरतः सर्वदेवमयीं देवी सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः रक्तपुष्पैस्तथा गन्धे वस्त्रालङ्करणैस्तथा भक्त्या हय पूजयेत् देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धि कार्यसिद्धिर्लभते नात्र संशयः पठति यः मर्त्यो नित्यमार्दोऽन्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिप
चितिपमुकुटलक्ष्मीर्लक्षणानां चिराय इति श्रीविश्वसारतन्त्रोक्तं चतुरक्षरी विष्णुवनिता कवचं नाम श्रीकमलाकवचम्।